गणेशपुराणं क्रीडाखण्ड सप्तमोऽध्यायः। विरजाय राक्षस्य विजयः। ब्रह्मोवाच वसिष्ठ वामदेवाद्य मुनयस्तनयं तदा जातं महोत्कण्ठश्रुत्वा दर्शनाय प्रतस्तिरे। यातगृहं कश्यपस्य तेनाथ परिपूजिताः विष्टरं पाद्यमर्घ्यं च दत्त्वा गां चापि दक्षिणाम्। बद्धाञ्जले पुटोऽवोचत् धन्योऽहं पितरौ तपः यदीन्द्रहरिपूज्यं वः पादपद्मं मयेक्षितम्। कञ्चिदागमने हेतुं ज्ञातुमीहे तपोधनाः तेषां मध्ये श्रेष्ठतमो वसिष्ठप्राह तं मुनिम्। वसिष्ठोवाच श्रुतस्ते तनयो ब्रह्मन् नारदात् सुमहोत्कटः तं द्रष्टुं त्वां च सम्प्राप्ता नान्यत् किञ्चित् प्रयोजनम्। कवच तत्कालं सादितिर्बालं दृष्टुं तेषामथनयत् उत्कटान् एष कर्माणि करिष्यति महोत्कटः। 32 वसिष्ठप्राह तं मुनिम्। अवतीर्णो महतेजाः परमात्मा विनायकः अनेकान् यस्य विघ्नाति भविष्यन्ति महामुने तानि सर्वाणि नश्यन्ति रक्षणीय क्षणक्षणे। यतोऽस्य रक्तो चरणो ध्वजाङ्कुशविराजितो ततः सम्पूजयामास मुनिकश्यपनन्दनम्। प्रार्थयामास सर्वैस्तं भूभारहरणं कुरु साधूनां पालनं देव दुष्टदानवघातनम्। ते सर्वे मुनयो जग्मुस्तं प्रणम्य यथागतम्। ततः स ख्यातिमगमन् नाम्ना कश्यपनन्दनः। एकस्मिन् दिवसे प्रातः स्नातुं याते मुनौ बहिः अस्वापयत् स्वतनयम् अदितिर्गृहमायया चकार यज्ञसंभारांस्तावदेका निशाचरीं विरजेत्यभिविख्याता विकराल्यक्षणानना। हलदन्ती दरीनासा पादचूर्णितभूधरा दीर्घस्तनी लज्जिह्वा गोपुरस्पर्धी सद्भगा। जग्राह बालकं सातु सर्वभक्ष्या निशाचरी क्षुदिता भक्षयच्छीघ्रं पक्वं रम्भाफलं यथा। शनैर्जगाम गगनं जलं पातुं भुवं ययौ पपौ जलं बहुतरं पपात पृथुलोदरा। मूर्छामवाप महतीं सर्पदृष्टो नरो यथा लोलोलधरणि पृष्ठे महाशूलवती यथा। मुञ्च मुञ्चेति जल्पन्ति पदं गन्तुमथक्षमा हाहाकारं प्रकुर्वन्ति घ्नन्ति वक्षशिरोमुखम्। तावद्देहान्तरे तस्य बभ्रुदे मुनिनन्दनः
विदार्य जठरं तस्य वक्षस्येव स्थितोऽभवत्। यथा जालं विदार्येव बहिर्याति महाझषः सा तदैव महारावं कृत्वा प्राणान् जहौखला। चूर्णयामास देहेन पञ्चयोजन गाण्ड्रुमान् विरजास्तेन प्रापिता निजधामस। दृष्टे स्पृष्टे कृपासिन्धो जगदीशे कथं भवेत् ज्ञानदे मोक्षदे नृणाम् आवृत्तिर्भवसागरे। अदितिर्गृहकार्याणि सम्पाद्य बहिरागत न ददर्श तदा बालं रुरोध भृशदुःखित। गृहे गृहे निरीक्ष्यैव नालभत् क्वापि बालकम् ततः पदधरापृष्ठे हाहाकारं प्रकुर्वती। अन्याश्च रुरोदुस्तस्याः श्रुत्वा रोदनमुच्चकैः आश्चर्यं परमं चक्रुः सर्वलोकाभयातुराः। सा शुष्कवदनादीना विललाप मुहुर्मुहुः मुखं च साञ्जने नेत्रे मृजन्त्यश्रुजलाकुले। कल्पद्रुम इव प्राप्तः केन नीतो ममार्भकः। वरदानं कथं तस्य वृथा स्याज्जगदीशितुः। दत्तं निधानं देवेन केन नीतं दुरात्मना। कथं मूढतरा जाता लब्धविज्ञानसागरा। कथं दरिद्रा जाताहं लब्ध्वा काञ्चन पर्वतम्। एवं विलपति वक्षो घ्नन्ति साप्याननं शिरः। आश्रमात् बहिरागच्छत् क्रोशमात्रं निशाचरीं ददर्श पतितां तस्य वक्ष्यस्येव च तां शिशुम्। क्रीडन्तं हास्यवदनं प्रबुद्धमिव कामिनम्। धावमाना तमादाय लिलङ्ग च चुचुम्ब च। वाचानन्दपूर्णा सा महद्भाग्यं ममाधुना। यद्राक्षसी शयान्मुक्तो बालको दैवयोगतः। ययो स बाला स्नात्वा सा निजमाश्रममण्डलम्। वृत्तान्तं सर्वमाचष्टे श्रुत्वा सोऽप्याह कश्यपः। भूतभावी विशेषज्ञैरुक्तं यन्मुनिभिः प्रिये तदेतत् सत्यमभवत् तदाशीर्वचनादयम्। जीवितोऽखिल भक्ष्याय बालक पुण्ययोगतः। ततो रक्षां चकारासो ददो दानान्यनेकशः। शान्तिकं कारयामास स्वस्तिवाचनपूर्वकम्। क्षणमात्रं न हतव्योदितिमेव समादिशत्। क्षणमात्रं न हतव्योदितिमेव समादिशत्। इति श्रीमदादि श्रीमन्महागणेशपुराणे क्रीडाखण्डे विरजा राक्षसी मोक्षणं नाम 7मोऽध्यायः।